यस मैं आओ, मैं बीच में आ रहा कभी शो इधर हो जाए थोड़ा सा। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। समन्ताचक्रवालेषु अत्रागच्छन्तु देवता, अत्रागच्छन्तु देवता, अत्रागच्छन्तु देवता। सद्धम्मं मुनिराजस् शृण्वन्तु सग्मुखदं। धम्मश्रवणकालो अयं वदन्ता, धम्मश्रवणकालो अयं वदन्ता। परितं धम्मश्रवणकालो अयं वदन्ता। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। ये सन्ता सन्तचित्ता ते शरणं शरणा एत्थलोकन्तरे वा भूमा भूमा च देवा। गुणगणगहना व्यापटा सब्बकालं एते आयन्तु देवा वरकनकम ए। मेरुराजेव सन्तो सन्तो सन्तोषहेतुं मुनिवरवचनं श्रोतुमग्गं समग्गा। सभ्येषु चक्रवालेषु यक्खा देवा च ब्रह्मणो यं अम्मेहि कथं पुण्यं। सब्बसम्पत्तिसाधकं सभ्येतं अनुमोदित्वा समग्गा शासनेरता। पमादरहिता हुन्तु आरक्षासु विशेषतो। शासनस्य च लोकस्य बुद्धिः भवतु सर्वदा। शासनं ते च लोकं च देवा रक्षन्तु सर्वदा। सद्धिं हुन्तु सुखी सभ्ये परिवारे हि अत्तनो अनीघा सुमना हुन्तु सह सभ्यैः ज्ञातिभिः। राजतो वा चोरतो वा मनुष्यतो वा अमनुष्यतो वा अज्ञेतो वा उदकतो वा पिशाचतो वा काणुकतो वा कंटकतो वा नक्षतो वा जनपदरोगतो वा असद्धम्मतो वा असंदिग्धितो वा असत्पुरुषतो वा चण्डहत्ति अश्वमेघगोणकुकुर अहिविच्छिता मणिसप्तदेति अर्जकर्कशुकरमैषयक्ष रक्षसादेः नानाभयतो वा नानारोगतो वा नाना उपद्रवतो वा सभ्ये आरक्षं गणहन्तु। पट्ठानपाली पच्चय निर्देशपाली हेतुपच्चयोति हेतु हेतु संपयुक्तकानं धम्मानं समुत्थानानं च रूपानं। हेतुपच्चयेन पच्चयो आरम्भणपच्चयोति। रूपायतनं चक्षुविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। सद्दायतनं श्रोतविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। गन्धायतनं घ्राणविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। रसायतनं जिह्वाविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। होटब्बायतनं कायविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। रूपायतनं सद्दायतनं गन्धायतनं रसायतनं होटब्बायतनं मनोधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। सभ्ये धम्मा मनोविज्ञानधातुयातं संपयुक्तकानं च धम्मानं आरम्भणपच्चयेन पच्चयो। यं यं धम्मं आरभ्य ये ये धम्मा उपपज्यन्ते चित्तचेतसिका धम्मा ते ते धम्मा तेषं तेषं धम्मानं आरम्भणपच्चयेन पच्चयो। अधिपतिपच्चयोति छन्दाधिपति छन्दसंपयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं। अधिपतिपच्चयेन पच्चयो। वीर्याधिपति वीर्यसंपयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं। अधिपतिपच्चयेन पच्चयो। चित्ताधिपति चित्तसंपयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं।
अधिपतिपच्चयेन पच्चयो विमंसाधिपति विमंस संपयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं अधिपतिपच्चयेन पच्चयो यं यं धम्मं गुरुं कत्वा ये धम्मा उपपज्जन्ते चित्तचेतसिका धम्मा ते धम्मा तेषं धम्मानं अधिपतिपच्चयेन पच्चयो अनन्तरपच्चयोति चक्षुविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो सूतविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो घानविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो जिह्वाविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो कायविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पच्चिमानं पच्चिमानं कुशलानं धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पच्चिमानं पच्चिमानं अभ्यागतानं धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पच्चिमानं पच्चिमानं अकुशलानं धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पच्चिमानं पच्चिमानं अभ्यागतानं धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पच्चिमानं पच्चिमानं कुशलानं धम्मानं अनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पच्चिमानं पच्चिमानं अकुशलानं धम्मानं अनन्तरपच्चयेन पच्चयो येषं धम्मानं अनन्तरा ये धम्मा उपपज्जन्ते चित्तचेतसिका धम्मा ते धम्मा तेषं धम्मानं अनन्तरपच्चयेन पच्चयो समनन्तरपच्चयोति चक्षुविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो सूतविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो घानविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो जिह्वाविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो कायविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानं च धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पच्चिमानं पच्चिमानं कुशलानं धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पच्चिमानं पच्चिमानं अभ्यागतानं धम्मानं समनन्तरपच्चयेन पच्चयो
पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अभ्यागतानं धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं अभ्यागतानं धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं समनन्तरपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं समनन्तरपच्चयेन पच्चयो येषं धम्मानं समनन्तरा ये धम्मा उपपज्यन्ते चित्तचेतसिका धम्मा ते धम्मा तेषं धम्मानं समनन्तरपच्चयेन पच्चयो सहजातपच्चयोति चत्तारो खन्दा अरूपिणो अन्यमन्यं सहजातपच्चयेन पच्चयो चत्तारो महाभूता अन्यमन्यं सहजातपच्चयेन पच्चयो ओक्खन्तिक्खणे नामरूपम् अन्यमन्यं सहजातपच्चयेन पच्चयो चित्तचेतसिका धम्मा चित्तसमुत्थानानं रूपानं सहजातपच्चयेन पच्चयो महाभूता उपादारूपानं सहजातपच्चयेन पच्चयो रूपेणो धम्मा अरूपेणं धम्मानं किञ्चिकाले सहजातपच्चयेन पच्चयो किञ्चिकाले न सहजातपच्चयो न पच्चयेन पच्चयो अन्यमन्यपच्चयोति चत्तारो खन्दा अरूपिणो अन्यमन्यपच्चयेन पच्चयो चत्तारो महाभूता अन्यमन्यपच्चयेन पच्चयो ओक्खन्तिक्खणे नामरूपम् अन्यमन्यपच्चयेन पच्चयो निश्चयपच्चयोति चत्तारो खन्दा अरूपिणो अन्यमन्यं निश्चयपच्चयेन पच्चयो चत्तारो महाभूता अन्यमन्यं निश्चयपच्चयेन पच्चयो ओक्खन्तिक्खणे नामरूपम् अन्यमन्यं निश्चयपच्चयेन पच्चयो चित्तचेतसिका धम्मा चित्तसमुत्थानानं रूपानं निश्चयपच्चयेन पच्चयो महाभूता उपादारूपानं निश्चयपच्चयेन पच्चयो चक्खायतनं चक्षुविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो सूतायतनं सूतविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो घानायतनं घानविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो जिह्वायतनं जिह्वाविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो कायायतनं कायविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो यं रूपं निश्चयमनोधातु च मनोविज्ञानधातु च वर्तन्ते तं रूपं मनोधातुया च मनोविज्ञानधातुया च तं सम्पयुक्तकानं च धम्मानं निश्चयपच्चयेन पच्चयो उपनिश्चयपच्चयोति पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं केषञ्चि उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं अभ्यागतानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं केषञ्चि उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अभ्यागतानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं अभ्यागतानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं उपनिश्चयपच्चयेन पच्चयो पुरिमा पुरिमा अभ्यागता धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं उपनिश्चयपच्चयेन पच्चयो कुतो भोजनंपि उपनिश्चयपच्चयेन पच्चयो उग्गरोपि उपनिश्चयपच्चयेन पच्चयो सेनासनंपि उपनिश्चयपच्चयेन पच्चयो पुरे जातपच्चयोति चक्खायतनं चक्षुविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो सोतायतनं सोतविज्ञानधातुजातं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो
गानायतनं गानविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो जिह्वायतनं जिह्वाविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो कायायतनं कायविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो रूपायतनं चक्षुविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो सद्दायतनं श्रोतविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो गन्धायतनं गानविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो रसायतनं जिह्वाविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो कोटब्बायतनं कायविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो रूपायतनं सद्दायतनं गन्धायतनं रसायतनं कोटब्बायतनं मनोधातुया तं सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो यं रूपं निश्चय मनोधातु च मनोविज्ञानधातु च वर्तन्ते तं रूपं मनोधातुया च सम्पयुक्तकानं च धम्मानं पुरे जातपच्चयेन पच्चयो मनोविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं किञ्चिकाले पुरे जातपच्चयेन पच्चयो किञ्चिकाले न पुरे जातपच्चयेन पच्चयो पच्छाजातपच्चयोति पच्छाजाता चित्तचेतसिका धम्मा पुरे जातस्य ईमस्य कायस्य पच्छाजातपच्चयेन पच्चयो आसेवनपच्चयोति पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं आसेवनपच्चयेन पच्चयो पुरिमा पुरिमा अकुशला धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं आसेवनपच्चयेन पच्चयो पुरिमा पुरिमा क्रियाव्याकता धम्मा पश्चिमानं पश्चिमानं क्रियाव्याकतानं धम्मानं आसेवनपच्चयेन पच्चयो कम्मपच्चयोति कुशला कुशलं कम्मविपाकानं खन्दानं कटत्ता च रूपानं कम्मपच्चयेन पच्चयो चेतना सम्पयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं कम्मपच्चयेन पच्चयो विपाकपच्चयोति विपाका चत्तारो खन्दा अरूपिणो अय्यमय्यं विपाकपच्चयेन पच्चयो आहारपच्चयोति कबलीकारो आहारो ईमस्य कायस्य आहारपच्चयेन पच्चयो अरूपिणो आहारा सम्पयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं आहारपच्चयेन पच्चयो इन्द्रियपच्चयोति चक्षुन्द्रियं चक्षुविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं इन्द्रियपच्चयेन पच्चयो श्रोतेन्द्रियं श्रोतविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं इन्द्रियपच्चयेन पच्चयो घानेन्द्रियं घानविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं इन्द्रियपच्चयेन पच्चयो जिह्वेन्द्रियं जिह्वाविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं इन्द्रियपच्चयेन पच्चयो कायेन्द्रियं कायविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं इन्द्रियपच्चयेन पच्चयो रूपजीवितेन्द्रियं कटत्ता रूपानं इन्द्रियपच्चयेन पच्चयो अरूपिणो इन्द्रिया सम्पयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं इन्द्रियपच्चयेन पच्चयो ज्ञानपच्चयोति ज्ञानङ्गाने ज्ञानसम्पयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं ज्ञानपच्चयेन पच्चयो मग्गपच्चयोति मग्गङ्गाने मग्गसम्पयुक्तकानं धम्मानं तं समुत्थानानं च रूपानं मग्गपच्चयेन पच्चयो सम्पयुक्तपच्चयोति चत्तारो खन्दा अरूपिणो अय्यमय्यं सम्पयुक्तपच्चयेन पच्चयो विपयुक्तपच्चयोति रूपिणो धम्मा अरूपिणं धम्मानं विपयुक्तपच्चयेन पच्चयो अरूपिणो धम्मानं रूपिणं धम्मानं विपयुक्तपच्चयेन पच्चयो अर्थिपच्चयोति चत्तारो खन्दा अरूपिणो अय्यमय्यं अर्थिपच्चयेन पच्चयो चत्तारो महाभूता अय्यमय्यं अर्थिपच्चयेन पच्चयो ओक्खन्तिक्खणे नामरूपं अय्यमय्यं अर्थिपच्चयेन पच्चयो चित्तचेतसिका धम्मा चित्तसमुत्थानानं रूपानं अर्थिपच्चयेन पच्चयो महाभूता उपादारूपानं अर्थिपच्चयेन पच्चयो चक्खायतनं चक्षुविज्ञानधातुया तं सम्पयुक्तकानं च धम्मानं अर्थिपच्चयेन पच्चयो
सोतायतनं सोतविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो घानायतनं घानविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो जिह्वायतनं जिह्वाविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो कायायतनं कायविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो रूपायतनं चक्षुविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो सद्दायतनं सोतविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो गन्धायतनं घानविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो रसायतनं जिह्वाविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो कोटब्बायतनं कायविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो रूपायतनं सद्दायतनं गन्धायतनं रसायतनं कोटब्बायतनं मनोधातुयातं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो यं रूपं निश्चय मनोधातु च मनोविज्ञानधातु च वर्तन्ति तं रूपं मनोधातुया च मनोविज्ञानधातुया च तं संपयुक्तकानं च धम्मानं अत्तिपच्चयेन पच्चयो नत्तिपच्चयोति समनन्तरा निरुद्धा चित्तचेतसिका धम्मा पच्चुपन्नानं चित्तचेतसिकानं धम्मानं नत्तिपच्चयेन पच्चयो विगतपच्चयोति समनंतर विगता चित्तचेतसिका धम्मा पच्चुपन्नानं चित्तचेतसिकानं धम्मानं विगतपच्चयेन पच्चयो अविगतपच्चयोति चत्तारो खंदा अरूपिणो अन्यमन्यं अविगतपच्चयेन पच्चयो चत्तारो महाभूता अन्यमन्यं अविगतपच्चयेन पच्चयो ओक्खन्तिक्खणे नामरूपं अन्यमन्यं अविगतपच्चयेन पच्चयो चित्तचेतसिका धम्मा चित्तसमुत्थानानं रूपानं अविगतपच्चयेन पच्चयो महाभूता उपादारूपानं अविगतपच्चयेन पच्चयो चक्कायतनं चक्षुविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो सोतायतनं सोतविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो घानायतनं घानविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो जिह्वायतनं जिह्वाविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो कायायतनं कायविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो रूपायतनं चक्षुविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो सद्दायतनं सोतविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो गन्धायतनं घानविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो रसायतनं जिह्वाविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो कोटब्बायतनं कायविज्ञानधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो रूपायतनं सद्दायतनं गन्धायतनं रसायतनं कोटब्बायतनं मनोधातुयातं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयो यं रूपं निश्चय मनोधातु च मनोविज्ञानधातु च वर्तन्ति तं रूपं मनोधातुया च मनोविज्ञानधातुया च तं संपयुक्तकानं च धम्मानं अविगतपच्चयेन पच्चयोति पच्चय निर्देशा निष्ठितो साधु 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 7 वाजता लागतो म्हणजे 7 वाजता